प्रजा प्रजा सर्वा सर्वा प्रजा प्रत्यं प्रत्यं प्रजा सर्वा सर्वा प्रजा प्रत्यं प्रजा प्रत्यं प्रत्यं प्रजा प्रजा प्रत्यं उदत् प्रत्यं प्रजा प्रजा प्रत्यं उत प्रजा इति प्राजाः प्रत्यं उदत् प्रत्यं प्रत्यं उदेत्येत्युत् प्रत्यं प्रत्यं उदेति उदेत्येत्युदुदेति तस्मात् तस्मादेत्युदुदेति तस्मात् एति तस्मात् तस्मादेत्येति तस्मात् सर्वः सर्वस्तस्मादेत्येति तस्मात् सर्वः तस्मात् सर्वः सर्वस्तस्मात् तस्मात् सर्व एवैव सर्वस्तस्मात् तस्मात् सर्व एव सर्व एवैव सर्वः सर्व एव मन्यते मन्यत एव सर्वः सर्व एव मन्यते एव मन्यते मन्यत एवैव मन्यते मां मां मन्यत एवैव मन्यते मां मन्यते मां मां मन्यते मन्यते मां प्रति प्रति मां मन्यते मन्यते मां प्रति प्रति मां मां प्रत्युदुत् प्रति मां प्रत्युत् प्रत्युदुत् प्रति प्रत्युदगादगादुत् प्रति प्रत्युदगाद उदगादगादुदगादितीत्यगादुदगादिति अगादितीत्यगादगादिति वैश्वदेवं वैश्वदेवमित्यगादगादिति वैश्वदेवम् इति वैश्वदेवं वैश्वदेवमिति वैश्वदेवगो शुक्रपात्रेण शुक्रपात्रेण वैश्वदेवमिति वैश्वदेवगो शुक्रपात्रेण वैश्वदेवगो शुक्रपात्रेण शुक्रपात्रेण वैश्वदेवं वैश्वदेवगो शुक्रपात्रेण गृह्णाति गृह्णाति शुक्रपात्रेण वैश्वदेवं वैश्वदेवगो शुक्रपात्रेण गृह्णाति वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेण गृह्णाति गृह्णाति शुक्रपात्रेण शुक्रपात्रेण गृह्णाति वैश्वदेव्यो वैश्वदेव्यो गृह्णाति शुक्रपात्रेण शुक्रपात्रेण गृह्णाति वैश्वदेव्यः शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति वैश्वदेव्यो वैश्वदेव्यो गृह्णाति गृह्णाति वैश्वदेव्यो वै वै वैश्वदेव्यो गृह्णाति गृह्णाति वैश्वदेव्यो वै वैश्वदेव्यो वै वै वैश्वदेव्यो वैश्वदेव्यो वै प्रजा प्रजा वै वैश्वदेव्यो वैश्वदेव्यो वै प्रजाः वैश्वदेव्य इति वैश्वदेव्यः वै प्रजा प्रजा वै वै प्रजास्तेजस्तेजः प्रजा वै वै प्रजास्तेजः प्रजास्तेजस्तेजः प्रजा प्रजास्तेजः शुक्रः शुक्रस्तेजः प्रजा प्रजास्तेजः शुक्रः प्रजा इति प्राजाः तेजः शुक्रः शुक्रस्तेजस्तेजः शुक्रो यच्छुक्रस्तेजस्तेजः शुक्रो यत् शुक्रो यच्छुक्रः शुक्रो यद्वैश्वदेवं वैश्वदेवं यच्छुक्रः शुक्रो यद्वैश्वदेवं यद्वैश्वदेवं वैश्वदेवं यद्वैश्वदेवगो शुक्रपात्रेण शुक्रपात्रेण वैश्वदेवं यद्वैश्वदेवगो शुक्रपात्रेण वैश्वदेवगो शुक्रपात्रेण शुक्रपात्रेण वैश्वदेवं वैश्वदेवगो शुक्रपात्रेण गृह्णाति गृह्णाति शुक्रपात्रेण वैश्वदेवं वैश्वदेवगो शुक्रपात्रेण गृह्णाति वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेण गृह्णाति गृह्णाति शुक्रपात्रेण शुक्रपात्रेण गृह्णाति प्रजासु प्रजासु गृह्णाति शुक्रपात्रेण शुक्रपात्रेण गृह्णाति प्रजासु शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति प्रजासु प्रजासु गृह्णाति गृह्णाति प्रजास्वेवैव प्रजासु गृह्णाति गृह्णाति प्रजास्वेव प्रजास्वेवैव प्रजासु प्रजास्वेव तेजस्तेज एव प्रजासु प्रजास्वेव तेजः प्रजास्मिति प्रजासु
एव तेजस्तेज एवैव तेजो दधाति दधाति तेज एवैव तेजो दधाति तेजो दधाति दधाति तेजस्तेजो दधाति दधातीति दधाति शतमानं भवति शतायुः पुरुषयतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्